सुप्रभातं मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सुधर्मामंच। साथियों, यदि इस सुधर्मा पत्रिका को और इस चैनल को यदि आप पहली बार देख रहे हैं तो आप अवश्य सब्सक्राइब करें इस चैनल को, नोटिफिकेशन बटन को ऑन करें और प्रतिदिन आप सुबह 7 बजे से संस्कृत में धारा प्रवाह जो है न्यूज पढ़ना सीखें, समाचार पत्र को पढ़ना सीखें और सुने। आइए, काश्मीरे यतिराज मठः उद्घाटितः। श्रीनगरं श्रीनगरे निर्मिता श्री यतिराज मठस्य शाखा जम्मू काश्मीर प्रदेशस्य राज्यपालेन मनोज सिन्हेन बुधवासरे उद्घाटिता। यदुगिरि यतिराज मठस्य शाखा सरस्वती भण्डाराख्यः अन्तर्जाल ग्रन्थालयस्य अत्र शिवपुरा नगरे निर्मितः। उद्घाटनं कृत्वा राज्यपालः अद्य काश्मीर देशस्य श्रीमत्याः संस्कृतेः परम्परायाश्च पुनरुज्जीवनस्य शुभं दिनम् अस्ति। श्री रामानुजाचार्याः स्वविशिष्टाद्वैत सिद्धांत द्वारा जगति शांतिं सौहार्दं सहनां च प्रासारयन् अत्रैव सः श्री भाष्यं विरचय्य श्री शारदा दिव्यै समार्पयत्। अतः स्यां पुण्यभूमौ मठस्य लोकार्पण कारणं तु मम सौभाग्यम् एव इति अकथयत्। श्रोतारः, अग्रे चंद्रयानं तृतीयम् अमेरिकस्य बाह्याकाश संशोधन संस्था नासा चंद्रस्य दक्षिण ध्रुव प्रदेशे यशस्वीतया लैंडर विक्रमस्य मंदम् अवतारणार्थं भारतदेशम् अभ्यनन्दत्। बाह्याकाश संबंधी अनेकासु योजनासु अस्माकं सहभागिनी संस्था इसरो अभूतपूर्वं यशः प्राप्नोत्। एवं चन्द्रस्योपरि नौकाम् अवतार्य अस्मिन् कार्ये जगति चतुर्थ स्थानम् अभजत भारतम्। एवं प्रपंचे न केनापि राष्ट्रेण साधितं चन्द्रस्य दक्षिण ध्रुव प्रदेशे नौकायाः अवतरणं कर्म भारतीय बाह्याकाश संशोधन संस्थया अधिगतम् इति विशेषः इति प्राशंसत्। अन्ये उपक्रमाः मंगलयानं द्वितीयं योजनान्तर्गतत्वेन मंगल ग्रहम् इति काचन नौका प्रेष्यते। शुक्र ग्रहान्वेषणाय नौका प्रेषणीया इति इसरो अभिप्रैति तदर्थं योजना व्यवस्थिता। तृतीयं गगनयानं बाह्याकाशे मानवं प्रेषयितुं भारतम् उद्युक्तं वर्तते। तदर्थं प्रयत्नाः क्रियमाणाः सन्ति। योजनायं 25-अधिक-द्विसहस्रतमे वर्षे कार्यान्विता भवेत् इति निरीक्ष्यते। चतुर्थं सूर्यमण्डलस्य संशोधनार्थम् आदित्य एल प्रथम नौका चन्द्रं प्रति 23-अधिक-द्विसहस्र सितंबर मासस्य द्वितीय दिने प्रेषिता। तो 23-अधिक-द्विसहस्रतमे वर्षे सप्तंबर मासस्य द्वितीय दिने प्रेषिता। भारतवर्षस्य प्रथम सौर मिशन अंतर्गत क्षेपणी PSLV सतीश धवन बाह्याकाश केन्द्रात् सूर्यं प्रति यशस्वीतया नभोमण्डले उदडयत्। अत्र सूर्यस्य अन्वेषिका नौका वर्तते। अनेन बाह्याकाश संशोधन क्षेत्रे अन्यं पराक्रमं प्रादर्शयन् भारतं सूर्यस्य अनेकविध विषयाणाम् अध्ययनाय परिकल्पितेयं नौका यदा नभोमण्डलं गतवती तदा सर्वे इसरो विज्ञानिनः हर्षम् अनुभूवुः। आदित्य प्रथम नौका लंग्रेज 20 प्रथम लंग्रेज पॉइंट प्रथम प्राप्य तत्र कक्षायां परिभ्रममाणा सूर्यस्य अध्ययनं करिष्यति। अनुवर्तते मित्राणि, पुनः अग्रे पठामः। संस्कृतं नाम जीवद्भाषा 49तम डॉक्टर VD हेगड़े मैसूरु। लोकाच्च लौकिकाः शब्दाः सिद्धा इति महाभाष्य वचनम्। लोको नाम संबंध निर्मितः। दशरथस्य पुत्रः रामस्य पत्नी भरतस्य अग्रजः राज्ञः पुरुषः इति प्रयोगाः संबंध बोधं जनयन्ति।
सोपि लोकतः सिद्ध एव। दशरथस्य पुत्र इति उक्ते जन्यजनक भावः, रामस्य पत्नी इत्युक्ते पतिपत्नी भावः, भरतस्य अग्रज इत्युक्ते उभयनिष्ठं भ्रातृम्, राज्ञः पुरुष इत्युक्ते स्वस्वामी भावरूपः सम्बन्धस्य प्रतीयन्। राज्ञः पुरुष इत्यत्र सम्बन्धो विशेषरूपेण सामान्यरूपेण च भासते। स्वस्वामी भावरूप विशेषात्मना संबंधत्वरूप सामान्यात्मना च तत्र संबंध षष्ट्यर्थ राजनिष्ठ स्वामित्व निरूपित स्वत्वात्मक संबंधाश्रय पुरुष इति बोध। आश्रयत्वादि तु संसर्ग मर्यादया भाषते, तत्र पुरुषो मुख्यं विशेष्यं, संबंधस्तु आधेयतया पुरुष विशेषणं, राजा तु आश्रयतया संबंध विशेषणं, संबंधस्तु आधेयतया राजानां प्रति विशेष। संबंधे षष्ठी संबंधश्च द्विष्ठः, षष्ठी विशेषणत्वेन विवक्षितात् एव भवति, न विशेष्यत्वेन विवक्षितात्। पुरुषपदं न प्रयुज्यते। राज्ञः इत्यत्र पुरुषपदस्य असमभिव्याहारेऽपि विशेषणत्वं स्वसामान्य निरूपितं प्रतीयते, तेन च आकांक्षितः संबंध इति तत्रैव षष्ठी। राज्ञ इति एतत् पद सन्निधाने पुरुषस्य संबंधित्वं प्रतीयते, नान्यथा। पुरुष इति प्रातिपदिकं तु स्वार्थमात्रे वर्तते इति प्रथमा सिद्ध्यति। एतद् विवेचनं शब्देन्दुशेखरानुसारेण उक्तेऽर्थे राजा पुरुषस्य इति प्रयोगो नास्ति। यदा तु पुरुषगतिष्वत्व निरूपत स्वामित्व रूप संबंधाश्रयो राजा इति बोधः, तदा पुरुषस्य राजा इति पुरुष शब्दात् षष्ठी भवत्येव। मित्राणि अग्रे सरामः। सुरक्षता साध्या नवदेहले संप्रति महत्या वैज्ञानिक प्रगत्या कृत्रिम बुद्धिमत्तायाः आविष्काराः प्रत्यहं जायमानाः सन्ति। कृत्रिम बुद्धिमत्तायाः अनुष्ठानं सर्वक्षेत्रेषु कर्तुं सर्वे देशाः सिद्धाः सन्ति। भारतदेशेऽपि कृत्रिम बुद्धिमत्ता वर्धनीया इति स्वयं प्रधानी एवं अभिप्रायं व्यक्तकरोत्। अन्ताराष्ट्रीय मार्ग प्रतिष्ठानस्य भारतस्य घटकेन गुरुवासरे आयोजिते समावेशे कृत्रिम बुद्धिमत्तायाः संचार सुव्यवस्थायाम् उपयोग विचारः चर्चापथं नीतः। तदा समावेशे भागिनः सुरक्षता तज्ञाः कृत्रिम बुद्धिमत्तायाः अन्वयेन अपघाताः न्यूनीभवन्ति। एवमेव संचारनिबीढता अपि नियन्त्र्यते इति अभ्युपआगच्छन् ज्येष्ठः निर्देशकः अमित कुमारः कृत्रिम बुद्धिमत्ता चालकस्य चलनवलनयोः विषये सूक्ष्म दृष्टिं स्थापयति। चालकस्य आलस्यं च अभिजानाति। यदि तस्य लक्ष्यं मार्गात् अन्यत्र अस्ति चेत् अथवा तेन अपायकारी चालनं कृतं चेत् कृत्रिम बुद्धिमत्ता तंत्रज्ञानं तस्मै जागरां प्रदास्यति। तथैव वाहनं नियन्त्रणे स्वीकृत्य अपघातम् अवरुणति। किंच कृत्रिम बुद्धिमत्ता अपघातानाम् अंकांशानां ग्रहणे मार्गमूल सौकर्याभिवर्धने च साहाय्यं प्रयच्छति। वेगवर्धनेन विद्युत् कोशस्य भारेण च विद्युत् चालित वाहनानि इतर वाहनानाम् अपेक्षया अपायकारिणी इति अब्रवीत्। मित्राणि अग्रे सरामः। व्याक्सीन् वार चित्रस्य प्रशंसा योधपुरं समग्रं प्रपंचम एव कंपितवते महामारकस्य कोरोना वैराणवे वेदौषधस्य संशोधने वैद्यकीयगणेन कृतः परिश्रमः जवनिकायाम् आगतः। दि व्याक्सीन् वार नामकं चलचित्रं प्रधानी नरेंद्र मोदी वीक्ष्य प्राशंसत्। चलचित्रं वीक्षितवान् प्रत्येकोऽपि भारतीयः अभिमानं वहति। अहं केवलं वैद्यकीयगणस्य श्रमं ज्ञातवान्, परं तत् अक्षिषा दृष्ट्वा आनन्दसमदन्। अग्रिमाये सन्तत्ये चित्रमेतत् बहुपयुक्तं विषयं ददाति। चित्रनिर्मापकम् अभिनन्दनमिति प्रधानी
प्रधाने कार्यक्रमे अवदत् चित्रस्य निर्देशकः अग्निहोत्रिः स्वगणस्य कार्यं श्लाघितवन्तं प्रधानिनं धन्यवादान् अर्पयत्। एतावता पूर्वं विवेकः अग्निहोत्रिः काश्मीर फाइल्स चित्रस्य निर्देशनम् अकरोत्। हिंदी प्रसिद्ध चलचित्र नटः नाना पाटेकरः अस्मिन् चलचित्रे मुख्य भूमिकां निर्वहत्। अग्रे सरामः IAF नवदशोत्तर अर्थात 19 वर्षोत्सवः प्रयागराज भारतस्य वायुसेनायाः 19 वर्षोत्सवस्य निमित्तम् अर्थात अक्टूबर मासे 8मे दिनांके कर्तुम् अर्थात रविवासरे समवस्थितं पूर्वसिद्धता संपन्ना। दश प्यारोत्पत्काः पुनः 32 विमानेन 8,000 पादोन्नतो कूर्तन् उत सस्यादीनां चौर्यं। नवदेहली G20 शृङ्खसभा कारणेन देहली नगरे मार्गान् कर्तुं मार्गपार्श्वे सस्यानि कुण्डानि स्थापितानि। तानि इदानीं क्रमशः दृश्यानि भवन्ति सन्ति। जनाः एतेषां चौर्ये प्रवृत्ताः इति ज्ञायते। सस्यानि PWD विभागः प्रमुखनगरेषु संस्थाप्य मार्गान् हरिन्मयान् अकरोत्। G20 शृङ्खसभायाः दिनेषु एतेषां रक्षणाय आरक्षकव्यवस्थापि कृता वर्तते, परन्तु शृङ्खसभायाः अनन्तरम् आरक्षकाः न्यूनाः सञ्जाताः इति कारणेन इदानीं सस्यानां गतिं प्राप्येत्। देहली द्वारे स्थापितस्य सस्यापि उत्सवस्यापि त्रयो भागाः अपि अपहृताः वर्तन्ते। मे मित्राणि अग्रे सरामः। सिक्किम प्रवाह संत्रस्तेभ्यः परिहारः। सिक्किम मेघस्फोटात् प्रवाहो भूत्वा महती हानिः सञ्जाता। तदर्थं सिक्किम राज्याय केन्द्र सर्वकारः 45 कोटि रूप्यकाणां परिहारं प्रादात्। अस्मै वर्षाय राज्यापन्न निर्वहण धनेन एतद्राशिः दत्ता वर्तते। आपन्न निर्वहण धनस्य उद्देश्यस्तु प्रवाह चण्डमारुत इत्यादि पीडितेभ्यः प्रदानं तत्स्थलादिकस्य पुनर्नवीकरणं च। अग्रे सरामः। एशियन क्रीडायां भारतं शतपदकदिशि ह्याङ्गझौ एशियन क्रीडाकूटस्य इतिहासे एतावता पूर्वं 70 पदकानि जितवत् भारतराष्ट्रं सद्यः 21 स्वर्णं 32 रजत तथा 34 कांस्येन सह 87 पदकानि च भारतस्य क्रीडालवः प्राप्य पदकपट्टिकायां चतुर्थ स्थानम् अरक्षन्। अग्रे सरामः। मे मित्राणि मित्रमणयः। जलांतर्गामी नौका भग्ना बीजिंग। चीना देशस्य जलांतर्गामिनी नौका अगस्त मासे भग्ना आसीत्। हरेद्रा समुद्रे शांडांग प्रांत समीपे घटना एषा घटी। जाले अपतत् इति 93 तथा 17 जलांतर्गामिनी कार्य निर्वहणे विफला। तत्र विद्यमानो आम्लजनकः रिक्तः। अतः तत्र विद्यमानाः नौकाचालकं 12 अधिकारिणः संयोज्य 55 जनाः मृताः अभवन् इति ब्रिटेन देशस्य एका पत्रिका वार्तां प्रकटितवती। परं चीनादेशः वार्तां निराकरोत्। चीनादेशः तां समुद्रजले अमेरिका अन्य देशानां जलान्तर्गामिन्यः नौकाः संलग्नं कर्तुम् ISO श्रृंखला जालम् अस्थापयत्। तत्र चीनान्तर्गामिनी संलग्ना। तदा इंजिन व्यवस्था भ्रष्टा। समीकरणाय 6 घंटाः यावत् प्रयत्ने कृते आम्लजनकः रिक्तो भूत्वा जलान्तर्गामिन्यां विद्यमानाः मृताः इति ज्ञायते। मे श्रोतारः प्रियमित्राणि अग्रे सरामः। गच्छामः अग्रे। फाशीवर्याय नोबेल प्रशस्तिः स्टॉकहोम नार्वे देशस्य लेखकः नाटककारः जान फाशीवर्य साहित्यक्षेत्रे अस्य अवसरस्य प्रतिष्ठितां नोबेल प्रशस्तिम् अविन्दत। प्रशस्तिं घोषयित्वा जान वर्यस्य नाटकानि लेखकानि च ध्वनिरहितानां ध्वनिभूतानि आसन् इति स्वीडन देशस्य प्रतिष्ठानेन प्रोक्तं। मंगलवारे वैद्यकीय क्षेत्रस्य भौतविज्ञान क्षेत्रस्य बुधवासरे रसायन विज्ञान क्षेत्रस्य च नोबेल प्रशस्तयः प्रकटिताः अभूवन्।
अर्थशास्त्र विभागस्य नोबेल प्रशस्तिः अग्रे उद्घोष्यते। नोबेल प्रशस्ति शरण्यां शान्ते साहित्यस्य च प्रशस्ति सर्वेषां लक्ष्यभूते क्वचित् एते प्रशस्ति विवादम् अपि अजनयताम्। अतः दीर्घकथाकाराणां रूप्यकरचरित्रीणाम् इतिहासकाराणां तत्त्वशास्त्रज्ञानां च अपेक्षया विभिन्न साधनां कृतवन्तः एव साहित्यक्षेत्रे चीयन्ते। अग्रे सरा अमृत कीर्ति पुरस्कार अमृतपुरी ख्यात साहित्यकाराय डॉक्टर एस.एल. भैरप्पवर्याय अमृतानंदमय्याः आश्रमेण प्रदीयमानः अमृत कीर्ति पुरस्कार मंगलवासरे प्रदत्ता। वेदेभ्यः संप्रदायेभ्यः ये योग्यं योगदानं दत्तवन्तः तेभ्यः अमृत कीर्ति पुरस्कारः प्रदीयते। मातुः अमृतानंदमय्याः 70तम वर्षे पुरस्कारः। अर्थात प्रिय मित्राणि 70तमे वर्षे पुरस्कार 1,53,000 षट्पञ्चाशदधिकचतुर्शतम् इति सः सरस्वती विग्रह भैरपवर्याय प्रदत्त। तं सुधर्म स नमो वाकम् अभिनन्दति। प्रिय मित्राणि अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्। मित्राणि यदि नूतनाः सन्ति भवन्तः प्रथमं शृण्वन्तः सन्ति, यदि पहली बार आप इस चैनल को देख रहे हैं तो सबसे पहले आप सब्सक्राइब करेंगे, नोटिफिकेशन ऑन करेंगे। साथियों, अन्य संस्कृत अनुरागियों तक भी आप इस समाचार को पहुंचाएंगे। नमः संस्कृत।